राधे कृष्ण। ओम श्री गुरुभ्यो नमः। श्रीमन्नारायणीयं दशकं नंबर 55 कालियनर्दन। अतवारिनि घोरतरं पणिनं प्रतिवारयितुं कृतधीर्भगवन् धृतमारिततीरकनीपतरुं विषमारुतशोषितपर्णचयम् आदिरुह्य पदाम्बुरुहेन च तं नवपल्लवतुल्यमनोज्ञरुचा कृतवारिनि दूरतरं न्यपतः परिगूर्णितघोरतरङ्गगणे भुवनत्रयभारप्रदो भवतो गुरुभारविकम्बिविजृम्भिजलां परिमज्जयति स्म तदुशतकं तटिनी जडिति स्फुटघोषवती अथ दिक्षो विदिक्षु परिक्षुपित प्रमिथोदरवारिनि नादपरैः उदकादुदकादुरगाधिपतिस्त्वदुपान्तमशान्तरुशान्तमणाः पणशृङ्गसहस्रविनिश्रुमर ज्वलदग्निगणोग्रविशाम्बुधरम् पुरतः पणिनं समलोकयत बहुशृङ्गिनमञ्जनशैलमिव ज्वलदक्षिपरिक्षरदुग्रविश श्वशनोष्मभरः समहाभुजगः परिदर्श्य भवन्तमनन्तबलं समवेष्टयतस्फुटचेष्टमहो आविलोक्य भवन्तमदाकुलिते तडगामिनि बालकधेनुगणे व्रजगेहतलेप्यनिमित्तशतं समुदीक्ष्य गता यमुनां पशुपाः अखिलेषु विभो भवदीयदशामवलोक्य जिहासुषु जीवभरम् पणिबन्धनमाशु विमुच्य जवात् उदगं यतः सजुषा भवता आदिरुह्य ततः पणिराजपणाननृते भवता मृतुपादरुचा कलसिञ्चितनूपुरमञ्जुमिलत्करकङ्कणसङ्कुल संक्वणितम् जगृषुः पशुपास्तुदुषुर्मुनयो ववृषुः कुसुमानि सुरेन्द्रगणाः त्वयि नृत्यति मारुतगेहपते परिपाहि समा त्वमधान्तगदात्। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। राधे कृष्ण।